श्रीपरमात्मने नमः अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यासक्तमनाः पार्थ योगैयुञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु ज्ञानं देहं स विज्ञानम् इदौ वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यते ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यतत् यत् तामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टता अपरेयमितस्त्वन्यां प्रकृतिर्विद्धि मे पराम् जीवभूतां महाभागो ययेदन्तार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तदा मत्तः परतरन्नान्यते किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं शूद्रे मणिघना इव रसोऽहमप्सु कौन्तेय प्रभाष्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषन्दृषु पुण्यो गन्धपृथिव्याञ्च तेजस्तास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमदामस्मि तेजस्तेजस्मि नामहम् बलं बलवताञ्चाहं कामरामगविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावाः राजसास्तामशाश्च ये मत्त एवेति तान् विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययं दैवी एषा गुणमयी मम माया दुरद्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः मायया पकृतज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते माम् जनासु कृतिनोऽर्जुन आतो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानीत्वात्मैव मे मतम् अस्तितः स हि युक्तात्मा मामेवानुत्तमाङ्गतिम्
बहूनां जन्मना मन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैस्कृतज्ञानाः प्रपद्यन्ते न्यदेवताः तन्तन्नियममास्ताय प्रकृत्या नियता स्वया यो यो यायं तनुं भक्तः श्रद्धया चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं सदया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्धवत्तुपलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेदन कश्चन इच्छाद्वेषसमुत्तेन द्वन्द्वमोहन मोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वकतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्मतद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूधातिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमत्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म सन्नितः अधिभूतं चरो भावः पुरुषशातिदैवतम् अधियज्ञोऽहमेवात्र देहे देहपृथावर अन्तकाले च मामेव मरन्मुक्त्वा कलेवरम्
प्रयाति समद्भावं याति नास्त्यत्र संशयः ययौ वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा दत्पावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामेवैष्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगफलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरौ वेदविदो वदन्ति विशन्ति यत्यतयो वीतरागाः यतिच्छन्तो ब्रह्मचर्यं चरन्ति तद्दे पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुद्ध्य च मूर्ध्न्यादायात्मनः प्राणम् अस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं सयाति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमाङ्गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्मन विद्यते सहस्रयुगपर्यन्तं महर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्तां देहो रात्रविधो जनाः अव्यक्तात् व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य वायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवद्यहरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः समाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्तपरः पार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस् तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं
वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः। धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसञ्ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतश्शाश्वते मते। एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुतिपार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अध्येदि तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ नवमोऽध्यायः राजविद्याराजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्याराजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावहमं धर्म्यं सुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मान् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्तानि सर्वभूतानि नश्चाहन्तेष्वस्थितः न च तानि भूतानि। पश्य मे योगमैश्वरं भूतभृन्न च भूतस्तः ममात्मा भूतपावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मस्तानीत्युभधारय। सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं। प्रकृतिं त्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगत् विपरिवर्तते।
अवधानन्ति मां मूढाः, मानुषीं तनुमाश्रितं परं भावमजानन्तर मम भूतमहेश्वरम्। मोगाशा मोगकर्मानग मोगज्ञानविचेतसः रक्षसी मासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः। यजन् भजन्त्यनन्यमनसग ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यदन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये रजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुता विश्वतो मुखम्। अहं क्रदुरहैयज्ञ स्वदाहमहमौषधम्। मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम्। पिताहमस्य जगतः माता दाता पितामहः। वेद्यं पवित्रमोङ्गारः ऋक्सामयजुरेव च। कतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानं निदानं बीजमव्ययम्। तपाम्यहमहौ वर्षं निगृहाण्युम् उत्सृजामि च। अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमं पाभूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान्। ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति। एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते। तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम्। येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः। तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च। न तु मामपि जानन्ति तत्त्वेना तस्यवन्ति ते। यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः। भूतानि यान्ति पूतेज्याः यान्ति मद्याजिनो भीमाम्। पत्रं पुष्पं फलन्तोऽयं यो मे भक्त्या प्रयच्छति। तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यतश्नासि यज्जुहोषि दधासि यत्। यत्तपस्सि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुभफलैरेवं मोक्ष्यसे कर्म बन्धनैः। संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि। समोऽहं सर्वभूतेषु
द्वेषोऽस्ति न प्रिय ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभ साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः शीघ्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तः मत्या जीमान् नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। ॐ श्रीपरमात्मने नमः अथ दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाभावो शृणु मे परमौ वचः यत्तेऽहं प्रीयमानाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनातिं च वेति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं तमश्चमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा तं समता तुष्टिः तपोधानैयशो यशः भवन्ति भावा भूतानां मत्त एव पृथक्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तता मद्भवा मानसा जाताः येषाल्लोक इमा प्रजाः एताौ विभूतियोगं च मम यो वेति तत्त्वतः सो विकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मद्वा भजन्ते मां बुधाभावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति चरमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं
येनुमामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यात्मभावस्तव ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजौ विभुम् आहुस्त्वा मृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतत्त्रितं मन्ये यन्मौ वदसि केशव नहि ते भगवन् व्यक्तिं विधुर्देवानधानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावनभूतेश देवदेवजगत्पते। वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां त्वौ व्याप्य तिष्ठसि गतौ विद्यामहै योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मना मनोयोगं विभूतिं च धनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषाम्रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणामनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुश्चिकरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अस्वस्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवशमश्वानां विद्धि मामृतोद्भवम् ऐरावतङ्गजेन्द्राणां नराणां च नराधिपम् आयुधानामहौ वज्रम् धेनूनामस्मि कामदुख प्रजनश्चास्मि गन्धर्वः सर्भानामस्मि वासुकिः
अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमश्चैयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशस्त्रप्रदामहं जशानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवततामहम् अक्षराणामकारोऽस्मि द्वन्द्वत्सामासिकस्य च अहमेवाक्षयः कालः दाता हौ विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधादृतिः क्षमा बृहत्सामततासानां गायत्रीचन्तसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्युदं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वमतामहं वृष्णीना वासुदेवोऽस्मि पाण्डवानन्दनञ्जय मुनीनामप्यहव्यासः कवीनामुशना कविः दण्डोदमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तस्ति विना यः स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष दूतेशदप्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावकच्छत्वं मम देचोंश सम्भवम् अथवा बहुनैतेन किञ्ज्ञातेन तवार्जुन विष्टव्याहमिदं कृत्स्नम् एकांश्चेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्जितं यत्त्वयोक्तौ वचस्तेन
मोहोऽयौ विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत्यतात्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्चख्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पात्ररूपाणि शतशोतशसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद्यसचराचरम् मम देहे गुडाकेश यच्छान् यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकात्पुददर्शनम् अनेकदिव्याभरणं दिव्यानेकोऽध्यदायुतं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदुपाशत्रुशीसा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेगता अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टः हृष्टरो माधनञ्जयः प्रणम्य शिरसा देवं कृतांजलिरभाषत अर्जुन उवाच पश्यामि देवां तव देवदेहे सर्वां तथा भूतविशेषसङ्घान् ब्रह्मानमीशं कमलासनस्थं ऋषीं च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं कतिनं चक्रिनं च तेजोराशिं सर्वतोदीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्गत्युतिमप्रमेयम् त्वमक्षरं परमौ वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्ययशाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनातिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमितन्तपन्तं
पृथिव्योरितमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुक्तं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घविशन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यो वसवो ये च साध्याः विश्वेश्विनौ मरुतः सूक्ष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वा विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपानम् बहूदरं बहुदं श्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तताहं नपस्पृशन् दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा त्रिधिन्नविन्धामि शमं च विष्णो घं श्राकरालानि च ते मुखानि दृष्ट्वैव कालालनसन्निभानि दिशो न जाने न लपे च शर्म प्रसीद देवेश जघन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणसूतपुत्रास्ततासौ सहास्मधियैरपि योधमुख्यैः वक्त्राणि ते परमाना विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्नादशनान्तरेषु सन्तुष्यन्ते शूर्णितैरुत्थमाङ्गैः यथा नदीनां बहवेऽम्बुवेगाः समुद्रवाभिमुखात्रवन्ति तथा धवामी नरलोकवीराः विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यशेग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोऽपिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपक नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः तिथेऽपि त्वा न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लपस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैव ते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं जयत्र
कर्णं ततान् यानपि योधवीरान् मया हतान् त्वञ्जहिमाव्यतिष्ठाः युध्यस्त्वजेताशिरने सपत्नान्। सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी। नमस्कृत्वा भूय एवाह कृष्णं सगद्गतं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रकृरश्यत्यनुरज्यते च। रक्षांसि भीतानि तिशोद्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यातिकर्त्रे। अनन्तदेवेश जगन्निवास त्वमक्षरं सदा सत्तत्पर यत्। त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निधानम्। वेतासि वेद्यं च परं च धाम त्वया ततो विश्वमनन्तरूप। वायुर्यमोऽग्निर्वरुणश्शशाङ्गः प्रजापतिस्त्वं प्रपितामहश्च। नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्ताददप्रष्टतस्थे नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। सकेति मत्वा प्रसभय्यदुग्धं हे कृष्ण हे यादव हे सकेति। अजानता महिमानन्तवेदं मया प्रमादात् तनयेन वापि। यच्चावहासार्तमसत्कृतोऽसि विहारशय्यासनभोजनेषु। एको तवाप्यच्युत तत्समक्षं तच्चामये त्वामहमप्रमेयम्। पितासि लोकस्य चराचरस्य त्वमस्य भूज्यश्च गुरुर्गरीयान्। न त्वत्समुच्यप्यतिखः कुतोऽन्यः लोकत्रयेभ्यः प्रथमप्रभाव। तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मेढ्यं। पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्यार्हसि देव सोढुम्। अदृष्टपूर्वं दृशितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे। तथैव मे दर्शय देवरूपं प्रसीद देवेश जघन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव। तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेतं रूपं परं दर्शितमात्मयोगात्। तेजोमयौ विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम्। न वेदयज्ञाध्ययनैर्न दानैः न चक्रियाभिर्न तपोभिरुग्रैः। एवं रूपः शक्तिः
ृलोके द्रष्टुन्त्वधन्येन कुरु प्रवीर माते व्यतामा च विमूढभावाक दृष्ट्वा रूपं घोरमीदृं ममेधं व्यभेदपि प्रीतमानः पुनस्त्वं तथैव मे रूपमिदं प्रपश्य सञ्जय उवाच इद्यर्जुनौ वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासमायासामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि सवृद्धः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवायाभ्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहौ वेतैर्न तपसा न दानेन च जेजया शक्य एवंविधो द्रष्टुं दृष्टवानसि मायता भक्त्या त्वनन्यया शक्यः अहमेवंवितोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृत् मत्परमः मद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम एकादशोऽध्यायः। ॐ श्रीपरमात्मने नमः अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये भक्ता त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्यमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यन्त कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽतिकरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि कथिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशित ते तत् चेतसाम्।
मय्येव मनातस्त्वमयि बुद्धिन्निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासोऽभ्यवसमर्थोऽसि मत्कर्म परमो भव मतर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततयोगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोद्विजते लोकः लोकान्नोद्विजते चयः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतौ यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न त्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशद्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्तङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमधिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते श्रद्धधानामत्परमाः भक्तास्ते धीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायोगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः सर्वं कृष्णा।